चचाल वसुधा चेलुः सकलाश्च महीधराः। जयेति देवाश्च मुदा तामुचुः सिंहवाहिनीं। तुष्टुवुर्मुनयश्चैनां भक्तिनम्रात्ममूर्तयः। दृष्ट्वा समस्तं संक्षुब्धं त्रैलोक्यममरारय। सन्नद्धाखिलसैन्यास्ते समुत्तस्थुरुदायुधाः। आह किमेतदिति क्रोधा दाभास्य महिषासुरः। अभ्यधावत तं शब्दमशेषैरसुरैर्वृतः। स ददर्श ततो देवीं व्याप्तलोकत्रयां दिशा। पादाक्रान्त्यानतभुवं किरीटोल्लिखिताम्बरां क्षोभिताशेषपातालां धनुर्ज्यानिःस्वनेन ताम्। दिशो भुजसहस्रेण समन्ताद्व्याप्य संस्थितां। ततः प्रववृते युद्धं तया देव्यां सुरद्विषां। शस्त्रास्त्रैर्बहुधा मुक्तैरादिपीतदिगन्तरं। महिषासुरसेनानिश्चिक्षुराख्यो महासुरः। युयुधे चामरश्चान्यैश्चतुरङ्गबलान्वितः। रथानामयुतैः षड्भिः रुद्रग्राख्यो महासुरः। अयुध्यतायुतानां च शस्त्रेण महाहनुः। पञ्चाशद्भिश्च नियुते रसिलो मा महाशुरः। अयुतानां शतैः षड्भिर्बाष्कलो युयुधे रणे। गजवाजिसहस्रौघ्रे रणेकैः परिवारितः। वृतो रथानां कोट्या च युद्धे तस्मिन्ययुध्यत। बिडालाख्यो युतानां च पञ्चाशद्भिरथायुतैः।